ॐ श्री गणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षं। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं माम, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानोचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवचोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारे स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा। गणादीन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपं, बिन्दुरुत्तररूपं, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या गणकऋषिः, निचृद्गायत्री छन्दः, श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते, स सर्वविघ्नैर्न बाध्यते, स सर्वतः सुखमेधते, स पञ्चमहापातकोपपातकात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयते, प्रातरधीयानो रात्रिकृतं पापं नाशयते, सायं प्रातः प्रयुञ्जानो अपापो भवति, धर्मार्थकाममोक्षं च विन्दते। इदमथर्वशीर्षमशिष्याय न देयं, यो यदि मोहात् दास्यते स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चते स वाग्मी भवति। चतुर्थ्यामनश्नं जपते स विद्यावान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजते स स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति। य एवं वेद। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं माम, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानोचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवचोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारे स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा। गणादीन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपं, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या गणकऋषिः, निचृद्गायत्री छन्दः, श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते, स सर्वविघ्नैर्न बाध्यते, स सर्वतः सुखमेधते, स पञ्चमहापातकोपपातकात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयते, प्रातरधीयानो रात्रिकृतं पापं नाशयते, सायं प्रातः प्रयुञ्जानो अपापो भवति। धर्मार्थकाममोक्षं च विन्दते। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यते स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चते स वाग्मी भवति। चतुर्थ्यामनश्नं जपते स विद्यावान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्याचरणं वेद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजते स वैश्रवणोपमो भवति। यो लाजैर्यजते स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजते स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वविद् भवति स सर्वविद् भवति य एवं वेद। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खलविदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं माम, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानोचानमवशेष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवचोत्तरात्तात्, अवदक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यते, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारे स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा। गणादीन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपं, बिन्दुरुत्तररूपं, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या गणकऋषिः, निचृद्गायत्री छन्दः, श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशिरो योऽधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयते प्रातरधीयानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दते। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यते स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चते स वाग्मी भवति। चतुर्थ्यामनश्नं जपते स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्याचरणं वेद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजते स वैश्रवणोपमो भवति। यो लाजैर्यजते स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजते स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति। य एवं वेद। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशेष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा। गणादीन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयते प्रातरधीयानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दते। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यते स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चते स वाग्मी भवति। चतुर्थ्यामनश्नं जपते स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्याचरणं वेद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजते स वैश्रवणोपमो भवति। यो लाजैर्यजते स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजते स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते। स सर्वविद्भवति स सर्वविद्भवति य एवं वेद। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशेष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो मा। गणादीन् पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या, गणकऋषिः, निचृद्गायत्री छन्दः, श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशिरो योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापातकोपपातकात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयते, प्रातरधीयानो रात्रिकृतं पापं नाशयते। सायं प्रातः प्रयुञ्जानो अपापो भवति, धर्मार्थकाममोक्षं च विन्दते। इदमथर्वशीर्षमशिष्याय न देयं, यो यदि मोहात् दास्यते स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चते स वाग्मी भवति। चतुर्थ्यामनश्नं जपते स विद्यावान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्याचरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजते स वैश्रवणोपमो भवति। यो लाजैर्यजते स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजते स वाञ्छितफलमवाप्नोति। यः साज्यसमिद्भिर्यजते स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महापापात् प्रमुच्यते, महादोषात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति। य एवं वेद। ॐ श्री गणपत्यथर्वशीर्षम्। अथ श्री गणेशमन्त्रस्तोत्रम्। उद्दालक उवाच। शृणुपुत्र महाभाग योगशान्तिप्रदायकं येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं चित्तं गूढं महामते। विक्षिप्तं च तथैकाग्रं निरोधं भूमिसंज्ञकं। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः। साक्षाद्योगेशयोगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता। सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रक। तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं स्वपुत्राय ध्यानादिभ्यः सुसंयुतं। तेन तं साधयति स्म गणेशं सर्वसिद्धिदं। क्रमेण शान्तिमापन्नो योगिवन्द्यो भवत्ततः। उद्दालक उवाच। शृणुपुत्र महाभाग योगशान्तिप्रदायकम्। येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं चित्तं गूढं महामते। विक्षिप्तं च तथैकाग्रं निरोधं भूमिसंज्ञकम्। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः। साक्षाद्योगेश योगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता। सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रका। तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं स्वपुत्राय ध्यानादिभ्यः सुसंयुतं। तेन तं साधयति स्म गणेशं सर्वसिद्धिदं। क्रमेण शान्तिमापन्नो योगिवन्द्यो भवत्ततः। उद्दालक उवाच। शृणु पुत्र महाभाग योगशान्तिप्रदायकं। येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं चित्तं गूढं महामते। विक्षिप्तं च तथैकाग्रं निरोधं भूमिसंज्ञकम्। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः। साक्षाद्योगेश योगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता। सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रका। तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं स्वपुत्राय ध्यानादिभ्यः सुसंयुतं। तेन तं साधयति स्म गणेशं सर्वसिद्धिदं। क्रमेण शान्तिमापन्नो योगिवन्द्यो भवत्ततः। उद्दालक उवाच। शृणु पुत्र महाभाग योगशान्तिप्रदायकं। येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं चित्तं गूढं महामते। विक्षिप्तं च तथैकाग्रं निरोधं भूमिसंज्ञकम्। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः। साक्षाद्योगेश योगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता। सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रका। तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं स्वपुत्राय ध्यानादिभ्यः सुसंयुतं। तेन तं साधयति स्म गणेशं सर्वसिद्धिदं। क्रमेण शान्तिमापन्नो योगिवन्द्यो भवत्ततः। उद्दालक उवाच। शृणु पुत्र महाभाग योगशान्तिप्रदायकं। येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं चित्तं गूढं महामते। विक्षिप्तं च तथैकाग्रं निरोधं भूमिसंज्ञकम्। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः। साक्षाद्योगेश योगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता। सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रका। तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं स्वपुत्राय ध्यानादिभ्यः सुसंयुतं तेन तं साधयति स्म गणेशं सर्वसिद्धिदं। क्रमेण शान्तिमापन्नो योगिवन्द्यो भवत्ततः। उद्दालक उवाच। शृणुपुत्र महाभाग योगशान्तिप्रदायकं येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं चित्तं गूढं महामते विक्षिप्तं च तथैकाग्रं निरोधं भूमिसंज्ञकं। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः साक्षाद्योगेशयोगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रक तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं स्वपुत्राय ध्यानादिभ्यः सुसंयुतं तेन तं साधयति स्म गणेशं सर्वसिद्धिदं। क्रमेण शान्तिमापन्नो योगिवन्द्यो भवत्ततः। उद्दालक उवाच। शृणुपुत्र महाभाग योगशान्तिप्रदायकं येन त्वं सर्वयोगज्ञो ब्रह्मभूतो भविष्यसि। चित्तं पञ्चविधं प्रोक्तं चित्तं गूढं महामते विक्षिप्तं च तथैकाग्रं निरोधं भूमिसंज्ञकं। तत्र प्रकाशकर्तासौ चिन्तामणिहृदि स्थितः साक्षाद्योगेशयोगज्ञैर्लभ्यते भूमिनाशनात्। चित्तरूपा स्वयं बुद्धिश्चित्तभ्रान्तिकरी मता सिद्धिर्माया गणेशस्य मायाखेलक उच्यते। अतो गणेशमन्त्रेण गणेशं भज पुत्रक तेन त्वं ब्रह्मभूतस्तं शान्तियोगमवाप्स्यसि। इत्युक्त्वा गणराजस्य ददौ मन्त्रं तथारुणिः। एकाक्षरं स्वपुत्राय ध्यानादिभ्यः सुसंयुतं तेन तं साधयति स्म गणेशं सर्वसिद्धिदं। क्रमेण शान्तिमापन्नो योगिवन्द्यो भवत्ततः। श्रीमुद्गलपुराणोक्तं श्रीगणेशमन्त्रस्तोत्रम्। अथ श्रीसूर्याष्टकम्। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजपुञ्जं च वायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धोकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजपुञ्जं च वायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धोकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजपुञ्जं च वायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धोकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेत्तु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजपुञ्जं च वायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धोकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगे प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजपुञ्जं च वायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धोकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगे प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजपुञ्जं च वायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धोकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। साम्ब उवाच। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृंहितं तेजपुञ्जं च वायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धोकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यजगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। स्त्रीतैलमधुमांसानि यस्त्यजेतु रविर्दिने न व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति। श्रीसूर्याष्टकं श्रीसूर्यार्पणमस्तु।